स्वागतम शुभ स्वागतम सर्वेभ्यः छात्रेभ्यः। अद्य वयम् सर्वनाम शब्देषु एतत् सर्वनाम शब्दस्य नपुंसकलिंग रूपाणि पश्यामः। सर्वनाम शब्दस्य एतत् नपुंसकलिंग रूपाणि कथं भवन्ति इति। यथा वयम् जानीमः एतत् नाम यत् अस्माकं समीपे भवति। एतत् इज द प्रनाउन यूज्ड टू रेफर द थिंग्स विच आर वेरी नियर टू अस। इन दैट ही हु इज वेरी नियर टू अस इन पुल्लिंग वी कॉल इट एषः। शी हु इज वेरी नियर टू अस इन स्त्रीलिंग वी कॉल एषा। And today we are going to learn etat napumsakalinge, which is very near to us. Etat, how, what are all the rupas we will see. Yatha vayam janimaha sarveshu pullinga strilinga napumsakalingeshu shabdaha saptasu vibhaktishu bhavati. So we know that the shabdas are in 7 vibhaktis and 3 vachanas. But before learning, you should always keep it in the mind that etat, this napumsakalinga shabda, changes only in prathama and dvitiya vibhakti in napumsakalinga. Remaining from tritiya vibhakti to saptami vibhakti, it remains as in the pullinga. We have learnt even the other shabdas also. Phala shabda we have learnt in napumsakalinga, akaranta phala shabda. Tatra kevalam prathama vibhakti dvitiya vibhaktau eva parivartanam. Tritiya vibhaktim arabhya saptami vibhakti paryantam napumsakalinga rupani pullinga rupani iva bhavanti. They are as same as like the pullinga. So to know more, let us see completely, but keep it in the mind. Let us learn this etat shabda napumsakalinge pathamaha prathamam anantaram etasya vishaye vayam adhyayanam kurmaha. Prathama vibhakti etat shabdah evam arabhyate. एतत् एते एतानि एतत् एते एतानि एतेन एताभ्याम एतैः एतस्मै एताभ्याम एतेभ्यः एतस्मात् एताभ्याम एतेभ्यः एतस्य एतयोः एतेषाम एतस्मिन् एतयोः एतेषु. नाउ आई विल रिपीट वन्स अगेन द शब्द. आई विल बी रिपीटिंग ट्वाइस. फर्स्ट टाइम व्हेन आई से लिसन, second time along with me you also please recite and say it loudly. Etat ete etani, etat ete etani, etat ete etani, etat ete etani, etena etabhyam etaihi, etena etabhyam etaihi, etasmai etabhyam etebhyah, एतस्मै एताभ्याम एतेभ्यः, एतस्मात् एताभ्याम एतेभ्यः, एतस्मात् एताभ्याम एतेभ्यः, एतस्य एतयोः एतेषाम, एतस्य एतयोः एतेषाम, एतस्मिन् एतयोः एतेषु, एतस्मिन् एतयोः एतेषु. एवम् एतत् शब्दः. एतत् शब्दः एतस्य अर्थः कः? व्हाट इज द मीनिंग? लेट अस लर्न the meaning of etat shabda. As I have told you, etat shabda napumsakalinga refers it. It is napumsakalinga, that it which is very near to us. Etat pustakam, understood? Like that we can tell. So now the context, as we know in sapta vibhaktishu katam etasya prayogaha bhavati, वयं पश्यामः. हाउ टू यूज यूसेजेस
एतत् पुस्तकम्, एतत् धनम्, अंडरस्टूड? एतत् अत्र अस्ति, इट इज देयर हियर। द्वितीय टू इट, अहम् एतत् पृच्छामि, आई आस्क दिस। तृतीय एतेन, एतेन किं प्रयोजनम्, व्हाट इज यूज बाय इट, व्हाट इज द यूज ऑफ इट, एतेन किं प्रयोजनम्। एतस्मै पुरस्कारः दीयते, इट इज गिवन टू इट। टू इज चतुर्थी विभक्ति, फ्रॉम वी यूज पंचमी विभक्ति। एतस्मात् शिलाखंडम स्वीकरोमि, फ्रॉम हियर आई टेक द स्टोन। एतस्याम्, एतस्य नाम आम्रफलम्, इट्स नेम इज मैंगो। एतस्मिन् मधुर रुचिः अस्ति, इन इट देयर इज अ वेरी स्वीट टेस्ट, इन दिस फ्रूट देयर इज अ वेरी स्वीट टेस्ट, एज यू नो प्रथम एतत् दिस, टू दिस, बाय दिस, टू दिस, फ्रॉम दिस, इट्स एंड इन इट वी यूज इन दिस कॉन्टेक्स्ट। नेक्स्ट वी विल लर्न दिस एतत् विथ नाउन, ओके? एज यू नो, एज आई हैव टोल्ड यू इन द प्रीवियस क्लासेस, दिस ऑल द सर्वनाम शब्दास विल बिकम विशेषणास व्हेन देयर इज ए शब्द। फॉर एग्जांपल, एतत् फलम् अगेन इन द्वितीय विभक्ति, बट एतत् फलम् वी आर टेलिंग ट्वाइस, बट यू शुड नॉट फील दैट सेम, दे आर चेंज। एतत् फलम्, दिस इज द फ्रूट। एतत् फलम् टू दिस फ्रूट। एतेन फलेन एतस्मै फलाय, एतस्मात् फलात्, एतस्य फलस्य, एतस्मिन् फले, like that, you can have it in all the vibhaktis and in all the vachanas. Let us learn how to frame questions out of this, for example, interrogative sentences. How to frame them, let us learn. Etat kim, etat atra asti, kim atra asti, aham etat kadami, एतेन केन, एतस्मै कस्मै, when sentence is there with एतस्मै, it will be replaced by कस्मै, then it will become the interrogative sentence. एतस्मात् कस्मात्, from it, from what, एतस्मात्, एतस्य, it's, कस्य, whose, एतस्मिन्, in it, कस्मिन्, in what, कस्मिन् is in what, this is what, to what, by what, to what, from what, whose, and कस्मिन्, in what, like that. You can also learn this एतत् शब्द in नपुंसकलिंगा also. Now let us learn this etat shabda with the help of the nouns, that is nama shabdena saha sarvanama shabdam pathamaha, arthat prathamam sarvanama shabdam pathami, anantaram nama shabdam pathami. Yatha etat phalam, ete phale, etani फलानि, एतत् फलम्,
एते फले एतानि फलानि एतेन फलेन एताभ्याम फलाभ्याम एतैहि फलैहि एतस्मै फलाय एताभ्याम फलाभ्याम एतेभ्यः फलेभ्यः एतस्मात् फलात् एताभ्याम फलाभ्याम एतेभ्यः फलेभ्यः एतस्य फलस्य एतयोः फलयोः एतेषां फलानां एतेषां फलानां एतस्मिन् फले एतयोः फलयोः एतेषु फलेषु एतेषु फलेषु सी नाउ वेरी क्विकली आई विल रीड प्लीज फॉलो एतत् फलम् एते फले एतानि फलानि एतत् फलम् एते फले एतानि फलानि एतेन फलेन एताभ्यां फलाभ्यां एतैः फलैः एतस्मै फलाय एताभ्यां फलाभ्यां एतेभ्यः फलेभ्यः एतस्मात् फलात् एताभ्यां फलाभ्यां एतेभ्यः फलेभ्यः एतस्य फलस्य एतयोः फलयोः एतेषां फलानाम् एतस्मिन् फले एतयोः फलयोः एतेषु फलेषु एंड नाउ विथ दिस वी विल लर्न हाउ टू मेक द क्वेश्चंस इंटरोगेटिव क्वेश्चंस एतत् एतत् विल बी रिप्लेस्ड बाय किम् एतत् किम् एते के एतानि कानि एतत् किम् एते के एतानि कानि एतेन फलेन क्षम्यताम् एतेन केन एताभ्यां काभ्यां एतैः कैः एतस्मै कस्मै एताभ्यां काभ्यां एतेभ्यः केभ्यः एतस्मात् कस्मात् एताभ्यां काभ्यां एतेभ्यः केभ्यः एतस्य कस्य एतयोः कयोः एतेषां केषाम् एतस्मिन् कस्मिन् एतयोः कयोः एतेषु केषु माय डियर स्टूडेंट्स फर्स्ट यू राइट डाउन दिस एतत् शब्द कंप्लीटली फर्स्ट then try to write phala shabda completely then write down kim shabda completely then with attaching them together you can learn it and keep it in the mind it works like a program computer program whenever you see etat shabda automatically you can frame the questions or anywhere you find the noun you it can be replaced by the pronoun easily so for that you have to work hard first note down the etat sarvanama shabda then phala athava pustaka shabda then kim shabda for your better understanding let me tell you first read this etat shabda then I will tell you phala shabda and kim shabda एतत् एते एतानि एतत् एते एतानि एतेन एताभ्याम् एतैः एतस्मै एताभ्याम् एतेभ्यः एतस्मात् एताभ्याम् एतेभ्यः एतस्य एतयोः एतेषाम् एतस्मिन् एतयोः एतेषु प्लीज नोट डाउन आई विल बी गिविंग यू सम टू मिनट्स टू नोट डाउन दिस मीन वाइल आई विल बी टेलिंग यू द फलशब्द अकारांत नपुंसकलिंग फल शब्द फलम फले फलानि फलम फले फलानि फलेन फलाभ्यां फलैः फलाय फलाभ्यां फलेभ्यः फलात् फलाभ्यां फलेभ्यः फलस्य फलयोः फलानां फले फलयोः फलेषु यदि भवन्तः पुस्तक शब्दम् इच्छन्ति तर्हि पुस्तक शब्दमपि लिखितुम् अर्हन्ति
पुस्तकं पुस्तके पुस्तकानि पुस्तकं पुस्तके पुस्तकानि पुस्तकेन पुस्तकाभ्यां पुस्तकैः पुस्तकाय पुस्तकाभ्यां पुस्तकेभ्यः पुस्तकात् पुस्तकाभ्यां पुस्तकेभ्यः पुस्तकस्य पुस्तकयोः पुस्तकानां पुस्तके पुस्तकयोः पुस्तकेषु हे पुस्तक हे पुस्तके हे पुस्तकानि। पश्यन्तु अत्र मुख्यं भवद्भिः द्रष्टव्यं यत् अकारान्त पुल्लिङ्गे अन्येषु शब्दरूपेषु संबोधना विभक्तिः भवति, परन्तु सर्वनामपदानां प्रयोगे संबोधना न भवति, संबोधना विभक्तिः न भवति। धन एवं अस्माभिः संपादितं वर्तते। अद्य सर्वेषां संपूर्णतया पुल्लिंग स्त्रीलिंग नपुंसकलिंगानां शब्दरूपाणि वयं पश्यामः। एतत् पुल्लिंगे एषः एतौ एते एतम् एतौ एतां एतेन एताभ्यां एतैः एतस्मै एताभ्यां एतेभ्यः एतस्मात् एताभ्यां एतेभ्यः एतस्य एतयोः एतेषाम् एतस्मिन् एतयोः एतेषु इति भवति। अनन्तरम् एषः प्रथमा एतं द्वितीया तृतीया एतेन चतुर्थी एतस्मै पञ्चमी एतस्मात् षष्टि एतस्य सप्तमी एतस्मिन् इति भवति। अनन्तरं तस्य प्रश्ननिर्माणम् एषः कः एतं कम् एतेन केन एतस्मै कस्मै एतस्मात् कस्मात् एतस्य कस्य एतस्मिन् कस्मिन् इति भवति। स्त्रीलिङ्गे रूपाणि एवं भवन्ति, यथा वयं जानीमः एषा एते एताः एताम् एते एताः एतया एताभ्याम् एताभिः एतस्यै एताभ्याम् एताभ्यः एतस्याः एताभ्याम् एताभ्यः एतस्याः एतयोः एतासाम् एतस्याम् एतयोः एतासु इति भवति। प्रथमा एषा, द्वितीया एताम्, तृतीया एतया, चतुर्थी एतस्यै, पञ्चमी एतस्याः, षष्ठी एतस्याः, सप्तमी एतस्याः इति भवति। शब्दनिर्माणम् एवं प्रचलति, एषा का एता काम् एतया कया एतस्यै कस्यै एतस्याः कस्याः एतस्याः कस्याः एतस्यां कस्याम् इति भवति। तदेव नपुंसकलिङ्गे एतत् एते एतानि एतत् एते एतानि, ओन्लि टु फार्म्स्। इफ् यु लर्न् फार् दि नपुंसकलिङ्ग यु विल् लर्न् कम्प्लीट्लि, बिकास् रिमैनिङ्ग् फ्रम् तृतीय विभक्ति टु सप्तमी विभक्ति यु हाव् लर्न्ट् इट् इन् पुल्लिङ्ग and the same pullinga will join here. For example, etat ete etani etat ete etani etena etabhyam etehi etasmai etabhyam etebhyah etasmat etabhyam etebhyah etasya etayoho etesham etasmin etayoho eteshu. Prathama etat, dvitiya etat, tritiya etena, chaturthi etasmai, पंचमी एतस्मात्, षष्ठी एतस्य, सप्तमी एतस्मिन्। एतस्य प्रश्न निर्माणम् एतत् किम्, एतत् किम्, एतेन केन, एतस्मै कस्मै, एतस्मात् कस्मात्, एतस्य कस्य, एतस्मिन् कस्मिन् इति भवति। मुख्यतया भवद्भिः प्रश्न निर्माणार्थं शब्दद्वयमपि ज्ञातव्यं भवति। भवताम् अनुकूलार्थम् अत्र त्यजामि। प्रथमा विभक्ति एतत् किम्, द्वितीया विभक्ति एतत् किम्, तृतीया विभक्ति एतेन केन, चतुर्थी विभक्ति एतस्मै कस्मै, पञ्चमी विभक्ति एतस्मात् कस्मात्, षष्ठी विभक्ति एतस्य कस्य, सप्तमी विभक्ति एतस्मिन् कस्मिन् इति सिद्ध्यति। एवम् अस्माभिः शब्दरूपाणि, तत्रापि एतत् शब्दस्य
पुल्लिंग स्त्रीलिंग नपुंसकलिंग रूपाणि पठितानि। तेषां प्रयोगः कथं करणीयः इति अभ्यासः कृतः। तेषां प्रश्ननिर्माणमपि अध्ययनं कृतं। भवतु शुभदिनं, भवतु अनुदिनं। धन्यवादः।